धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम्। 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 धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम्।
धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्।
धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् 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 धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम्
धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्। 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 धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यास्तं तं मङ्गलं प्रणमाम्यहम्।
धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् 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 धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम्
धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्त्यस्तं तं मङ्गलं प्रणमाम्यहम्